मन्दहासदासपोषण वारणानि विनुतसाध्यराय मङ्गलम् चारुमेघरूपाय चन्दनादिचर्चिताय हारसकटशोभिताय भूरिमङ्गलम् ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलजसदृशदेहाय चारुमङ्गलम् देवकी सुपुत्राय देवदेवोत्तमाय भावजातगुरुवराय भव्यमङ्गलम् पुण्डरीकाक्षाय पूर्णचन्द्रवदनाय अण्डजावाहनाय अतुलमङ्गलम् विमलरूपाय विदितवेदान्तवेद्याय सुमुखचित्तकामिताय शुभ्रमङ्गलम् रामदासाय मृदुरहृदय कमलवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम् रामचन्द्राय जनकराजमनोहराय मामकाविशदाय महितमङ्गलम् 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 कर्पूरमङ्गलम् पूर्णचन्द्राय महनीय गुणात्मने चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम् वेद वेदान्त वेद्याय वेकश्चामरमूर्तये पुंसां मोहन रूपाय पुण्यश्लोकाय मङ्गलम् मङ्गलाशासनकरे मदाचार्य पुरोगमे सर्वैश्वर्पूर्वैराचार्यै सत्पुराय सुमङ्गलम् नीलाचार्यवासाय नित्याय परमात्मने सुभद्राबलभद्राय जगन्नाथाय मङ्गलम् कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् श्रियङ्कान्ताय कल्याणनिधे निधेर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवे